Namaste devotees. On this Monday, let's listen to a very powerful Sri Mahadev mantra. This mantra is told by Sootha Muni. This mantra, when heard for continuous 48 days, solves relationship problems, removes fear, and gives freedom from long-running problems. Now, let's listen to this powerful Mahadev mantra. Before that, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. कृतार्थः क्लेशनिर्मुक्तो भक्त्या परवशो भवेत्। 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 कृतार्थः क्लेशनिर्मुक्तो। भक्तो भक्त्या परवशो भवेत्। कृतार्थः क्लेशनिर्मुक्तो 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 भक्त्या। भक्त्या परवशो भवेत्। कृतार्थः क्लेशनिर्मुक्तो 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 भक्त्या परवशो भवेत्।